श्री हरि शरणम। आप सभी को जय श्री राधे, जय श्री कृष्णा। अगर आप कर्मकांड, पूजा मंत्र विधि, स्तोत्र, व्रत कथा व सनातन धर्म से जुड़ी समस्त जानकारी प्राप्त करना चाहते हैं तो इस YouTube चैनल को अभी सब्सक्राइब करें। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवते प्रथम स्कंधे दशमोऽध्यायः। शौनक उवाच। हत्वा स्वरिक्तस्पृध आततायिनो युधिष्ठिरो धर्मभृतां वरिष्ठः सहानुजै प्रत्यवरुध्य भोजनः कथं प्रवृत्ता किमकारसि ततः। सूत उवाच। वंशं कुरोर्वंशदवाग्निनिर्हृतं संरोहयित्वा भवभावनो हरिः निवेशयित्वा निजराज्यैश्वरो युधिष्ठिरं प्रीतमना बभूवः। निशम्य भीष्मोक्तमथाच्युतोक्तं प्रवृत्ति विज्ञानविधूत विभ्रमः। ससासगामिन्द्रैवाजिताश्रयः पर्युद्युपान्ता मनुजानुवर्तितः। कामं ववर्ष पर्जन्यः सर्वकामदुघामहे शिशिचुः स्म व्रजान् गावः पयशोधस्त्वतिर्मुदा। नद्यः समुद्रा गिरया सवनस्पतिविरुधा फलन्त्योखदया सर्वाः काममन्वृतुतस्य वै। नाधयो व्याधयः क्लेशा दैवभूतात्महेतवः अजातशत्रावभवन् जन्तूनां राज्ञी करहिचित्। उषित्वा हस्तिनपुरे मासान् कतिपयान् हरिः सुहृदां चाभिशोकाय स्वसुश्च प्रियकाम्यया। आमन्त्र चाभ्यनुज्ञातः परिस्वाज्याभिवाद्यतम् आरुरोह रथं कैश्चित् परिष्वक्तोऽभिवादितः। सुभद्रा द्रौपदी कुन्ती विराटतनया तथा गान्धारी धृतराष्ट्रश्च युयुत्सुर्गौतमो यमौ वृकोदरश्च धौम्यश्च स्त्रियो मत्स्यसुतादयः न शेहिरे विमोह्यन्तो विरहं सार्गधन्वनः। सत्सङ्गान् विमुक्तदोषङ्गो हातुं नो सहते बुधः कीर्तिमानं यशो यस्य शक्रिदाकर्णरोचनम्। तस्मिन्यस्तधियः पार्थः सहेरन् विरहं कथं दर्शनस्पर्शसंलाप शयनासन भोजनैः सर्वे ते निमिषैः रक्षेस्तमनो द्रुतचेतसः वीक्षन्तः स्नेहसम्बन्धा विचेलुस्तत्र तत्रः। न्यरुधन्नुदकल्बाष्पमोत्कण्ठ्या देवकीसुते निर्यात्यकारणो भद्रमिति स्याद् बान्धवस्त्रियः। मृदङ्गशङ्खभैर्यश्च वीणापडवगोमुखाः दुन्दुर्यानकघण्टाद्या नेदुर्दुन्दुभयस्तथा प्रसादशिखरारूढाः कुरुनार्यो दिदृक्षया ववृष्युः कुसुमैः कृष्णं प्रेमव्रीडास्मिन्ते क्षणाः। शीर्षात्पत्रं जग्राह मुक्तादामविभूषितं रत्नदण्डं गुणाकेशः प्रियः प्रियतमस्यः। उद्धवः सात्यकिश्चैव व्यजने परमाद्भुते विकीर्यमाणा कुसुमै रेजे मधुपते पते। अश्रूयान्ताशिषः सत्यास्तत्र तत्र दुजेरिताः नानुरूपाश्च निर्गुणस्य गुणात्मनः। अन्योन्यमासीत् सञ्जल्पा उत्तमश्लोकचेतसां कौरवेन्द्रपुरस्त्रीणां सर्वश्रुतिमनोहरः। स वै किलायं पुरुषः पुरातनो य एक आसीद् विशेषयात्मनि अग्रे गुणेभ्यो जगदात्मनीश्वरे निमीलितात्मनिशिसुप्तशक्तिषु स एव भूयो निजवीर्यचोदितां स्वजीवमायां प्रकृतिं शिश्रिक्षतीम् अनामरूपात्मनिरूपनामिनी विदित्समानो नुससार शास्त्रीकृत
सा वा अयं यत्पदमत्र शूरयो जितेन्द्रियानिर्जितमातरिश्वनः पश्यन्ति भक्त्युत्कलितामलात्मना नन्वेष सत्त्वं परिमार्ष्टुमर्हति स वा अयं सख्यनुगीतसत्कथो वेदेषु गुह्येषु च गुह्यवादिभिः य एक ईशो जगदात्मलीलया सृजत्यवत्यति न तत्र सज्जते यदा ह्यधर्मेण तमो धियो नृपा जीवन्ति तत्रैष हि सत्त्वतः किल धत्ते भगं सत्यमृतं दयां यशो भवाय रूपाणि दधद्युगे युगे अहो अलम श्लाघ्यतमं यदोकुल महो अलम पुण्यतमां मधोर्वनम् यदेश पुंसा वृषभा श्रियापते स्वजन्मना चंक्रमणेन चांचति अहो बताश्वर्यशस तिरस्करी कुशस्थले पुण्ययशस्करी भुवः पश्यन्ति नित्यं यदुनाग्रहेषितं स्मितावलोकं स्वपतिं स्मयत्प्रजाः नूनं व्रतस्नान् हुतादिनेश्वरः समर्चितो ह्यस्य गृहीतपाणिभिः पिबन्ति याः शक्यधरामृतं मुहुर्व्रजस्त्रियः सम्मुहुर्यदाशयाः या वीर्यशुल्केन हृता स्वयंवरे प्रमथ्य चैद्य प्रमुखानि सुष्मिनः प्रद्युम्न शाम्बाम्बसुतादयो परा याश्चार्हता भौमवधे सहस्रशः एता परं श्रीत्वमपास्तपेशलं निरस्तशौचं बत साधु कुर्वते यासां गृहात् पुष्करलोचनः पतिर्नाजातोपैत्याहृतभिर्यदि स्पृशन् एवं विधा गदन्तीनां सा गिरः पुरयोषितां निरीक्षणेनाभिनन्दन् सस्मितेन ययौ हरिः अजातशत्रुः प्रीतिनां गोपीथाय मधुद्विषः परेभ्यः शङ्किता स्नेहात् प्रायुङ्क्त चतुरङ्गिणीम् अथ दूरागतान् सौरिः कौरवान् विरहातुरान् शनिवर्त दृढं स्निग्धान् प्रायास्त्वनगरीं प्रियैः कुरुजाङ्गलपाञ्चालान् शूरसेनान् सयामुनान् ब्रह्मावर्तं कुरुक्षेत्रं मास्यान् सारस्वतानथ मरुधन्वमतिक्रम्य सौवीराभिरयो परान् आनर्तान् भार्गवोपगाच्छ्रान्तबाहो मनाग्विभुः तत्र यैर्हरिः प्रत्युद्यतार्हणः सायं भेजे दिशं पश्चात् गविष्ठो गां गतस्तदा। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषेयोपाख्याने श्रीकृष्ण द्वारकागमनं नाम दशमोस्तवः। श्रीकृष्णाचरणकमलार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः।